ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच ज्ञायासि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन त्वं कर्माणि घोरे मां नियोजयसि केशव। वमिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां। न कर्मणारम्भ नैष्कर्म्य पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिसमधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशः कर्म सर्वा प्रकृतिर्जैर्गुणे। कर्मेन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियार्थं विमूढात्मा मिथ्याचारस्य उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रिये कर्मयोगं सक्ता स विशिष्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैर्कर्मयोगं सक्ता स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणा शरीरयात्रपि च तेन प्रसिद्धेद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थकर्म कौन्तेय मुक्तसङ्गसमाचरः। सह यज्ञः प्रजा सृष्टा पुरोवाच प्रजापतिः अनेन प्रसविष्यत्यमेष वोविष्टकाममुदुक्। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगानि वो देवा ध्यासन्ते यज्ञभावितः ते दैत्यान् प्रदायेभ्यो यो भुक्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषे भुजन्ते ते वच पापा ये पञ्चन्यात्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्यादन्यसम्भवा यज्ञाद् भवति पर्जन्यो यज्ञात् कर्म समुद्भवः। कर्म ब्रह्मोद्भय विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्ययज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्र नानुर्वर्तयति हया अघायुन्द्रिया रामो मोघं पार्थ स जीवति। यस्मान्तरिरति देवस्त्यादान् मृत्युश्वमनवान् आत्मन्येव च सन्तुष्टस्तस्य कार्य न विद्यते। नैव तस्य कृतेनार्थो नाकृतेनैव कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः कार्यकर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः। कर्मणेव संसिद्धिमस्थिता जनकादयः। लोकसङ्गमहमेवापि सम्पश्यन् कर्तुमर्हसि
यदच्चारति श्रेष्ठस्त देवतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्त्यते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्ययं न वर्तये जातु कर्मण्यतन्द्रितः मम वर्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्या कर्म चेदहं शङ्करस्य च कर्ता सामुपन्यामि प्रजा सक्तां कर्मण विद्वांसो यथा कुर्वन्ति भारत कुर्यान्द्विदास्तथा सक्तं शीर्षे लोके सर्वङ्गमं मनबुद्धिमेदं जनयेदज्ञानाकर्मसङ्गिणां जोषये सर्वकर्माणि विद्यानुक्ता समाचरणं प्रकृते क्रियमाणामि गुणैः कर्मणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववितुं महाभावो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त्य इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सजन्ते गुणकर्मसु तान् कृष्णविदोन्मन्दान् कृष्णस्विन्यविचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशी निर्ममो भूत्वा युद्धस्त्वं विगतज्वरः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवः श्रद्धान्वतो न सूयन्तो मुच्यते तेभिकर्मणः ते ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तां निविद्धि नष्टान् चेतसा सदृशं चेष्टते स्वस्य प्रकृतिज्ञानवानपि प्रकृतियान्ति भूतानि निग्रहाहि करिष्यति इन्द्रियसेन्द्रियस्वार्थे रागद्वेषो व्यवस्थितो तयोर्नवश्यमागच्छेतो यस्य पिरिपन्थिनो श्रेयान् स्वधर्मविगुणः परधर्मास्त्वनुष्ठितात् सधर्मेणिधनं श्रेयः परधर्मो भयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्णेय बलादीव नियोजितः श्रीभगवानुवाच कामैष क्रोधैष रजो गुणसमुद्भवः महाशनो महापाप्ना विद्धेनमिह वैरिणं द्रुमेण व्रियते बहिर्थ यथादर्शो मलेन च यथोलब्ने वृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमच्युते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात्त्वमिन्द्रियाणाद्यो नियमं भरतर्षभ पाप्नानं प्रजहिनेन ज्ञानविज्ञाननाशनम् इन्द्रियाणि परण्याहुरिन्द्रियेभ्यः परमनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धिः परबद्ध्वा संस्तभ्यात्मानमात्मनः मात्मना जहिष्यतृमहाभावो कामरूपं दुरासदम् ॐ तत्सदिति
श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः, हरये नमः, हरये नमः।